इस कार्यक्रम के पुण्यार्चक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली, अजमेर, राजस्थान। नारेली में भी ऑनलाइन शांत धर्म, नारेली का चांदखेड़ी, तो नारेली सब। नारेली के भगवान ही, वो तो एक चीज ऐसी है कि ऑनलाइन तो क्या, उसका तो मन से भी ध्यान करोगे तो भी तुम्हारा बेड़ा पार है। ज्ञानोदय तीर्थ में स्थित जो मुनिसुव्रत नाथ भगवान है, उनका तो शक्ति ऐसी है, विश्व की पहले सबसे बड़ी एनर्जी, सबसे बड़ी ताकत उसमें है। उसका तो स्वयं शांति धारा करता है तो धन्य है, यदि वो ऑनलाइन भेज के करवाता है तो भी उतनी भागीदार है, और यदि मन से भी ध्यान करता है तो भी उस मूर्ति की इतनी शक्ति है कि मन से ध्यान करने के लिए वह मूर्ति उस भक्तांबर के श्लोक को सत्य करती है कि हे भगवान तत्संग कथापि जगताम दुरतानि अंतिम। आपका स्मरण तो ठीक रहा, आपका नाम और आपका कथा का स्मरण करते ही पापों का क्षय हो जाता है। ऐसी वो ज्ञानोदय स्थित मुनि सुव्रतनाथ भगवान की है। अभी उसका भी प्रश्न आया था कि वहां की मूर्ति में आज भी लोग ऑनलाइन कर रहे हैं। मिश्री बाबू ने विकास के पास समाचार भेजा कि ऐसी आज भी इस स्थिति में, ऐसे लॉकडाउन के अंदर एक दिन भी ऐसा नहीं गया जब वहां पर शांति धारा मुनि सुव्रतनाथ के लोग नहीं कर रहे हो। जब मैंने कहा क्यों नहीं करेंगे, वो मूर्ति ही ऐसी विपदाओं के लिए तो है। तभी तो मैंने उस मूर्ति को जब मिला था तो सारे भारत से कहा था एक अलौकिक शक्ति मिली है जो सारे भारत के लिए एक संजीवनी बूटी का काम करे। शिरस्तट रत्न दीप्ति तोया विभासि चरणा भुजयुग्ममीशम् अर्हन्ते मुन्नते पदे पदे माभिनम्य तन्मूर्ति शोधदभिषेक विधिं करेसि। अथ पौराणिक देववंदनायां पूर्वाचार्य गणसकर्षार्थं भाव पूजा बंधस्तौ समेतं श्री पंचमागुरुभक्तिपुरस्सर कायोत्सर्गं कुर्वेऽहं। नौवर्णमुकार प्रतिमा जिनस्य संस्नापयन्ति पुरहूत मुखादयष्टा सद्भावलब्धि समयादि निमित्त योगा तत्त्वेव मुज्ज्वल दिया कुसुमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्रीपीठक्लप्ते विशदाक्षतोदयी श्रीप्रस्तरे पूर्णशशाङ्ककल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ति श्रियां लिखामि। ॐ ह्रीमरं श्रीकारलेखनं करोमि। कनकाद्रिनिभं कम्रं पावनं पूर्णकारणं स्थापयामि परमपीठं जिनस्नाये भक्तिता। ॐ ह्रीं परमपीठ स्थापनं करोमि। जिन्होंने केसर को उपयोग किया। हर सुधर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रि वर्धस्य नंद जय पाठ पदावलेभि सिंहासने जिन भवन्तमहं श्रयामि। वृष्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् तापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ॐ ह्रीं श्री धर्मान भवन पांडुकशिला पीठे सिंहासने तिष्ठ तिष्ठ। हे भगवन नमोस्तु नमोस्तु नमोस्तु। तीर्थे कृष्ण परवर्य विधौ सुरेन्द्र क्षीराब्धिवारिभिरपूरय दुग्धकुम्भ तास्यां दृशा विभावयथार्णीयान् संस्थापये कुसुम चन्दन भूषिताग्रान् सात कुंभे कुंभोदान क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चन्दनादि सुचर्चितान्। ॐ ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। सुर परमादिगानै वादित्रपुर जय शब्द कला प्रशस्तै उद्गीयमान जगति पति कीर्ति में नाम पीठस्थलिं वसुविधार चर्योल्लसामि। ॐ निष्पृताय जिनाय अर्घं निर्पामति स्वाहा। निगडैरपि हीनताप्त गत्वापि भक्तिवशदा। परमादिदेव त्वं सीय कल्मष गणोन्मथनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तल्जनविचिति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। सकल भुवननाथं तव जनेन्द्रं सुरेन्द्रैरपि स्नातकं स्नापयामः। गतिश्वारा बिन्दुरेक्पणा प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। मंगलमय सुप्रभात। आज सभी का दिन मंगलकारी बने, यही भावना करता हूँ। समस्त के जीवन में सुख शांति समृद्धि आरोग्यता ऐश्वर्यता हो, यही भावना करते हैं। साथ ही साथ प्रतिदिन ज्ञानोदय क्षेत्र में शांति धारा करने का सौभाग्य जिन श्रावक श्रेष्ठ को प्राप्त होता है, श्रावक श्रेष्ठ श्रीमान सुभाष जी, सरोज, रेणु, अंजलि, आरती, आरव, कुमम, कमल, सचदेवा, सानवी, आदित्य प्रधान परिवार, सोनीपत निवासना, पूरे परिवार की मंगल भावना और शुभकामना प्रेषित करता हूँ। श्रीमती शक्कर देवी जी जैन, विनोद जी, सुमन जी, जनैन जी, अर्चना जी, संजय जी, सुनीता जी, ज्योति जी, मिल्की जी, नैन्सी जी, निशी जी, आदर्श जी, रिदान जी, शिवनी निवासना, समस्त परिवार से रुचि बहन के लिए बहुत बहुत मंगलवार शुभकामना। श्रीमान सुनील जैन, श्रीमती साधना जैन, अमन जैन, रुचि जैन, निवास जैन, समस्त परिवार के लिए मंगल भावना और शुभकामना। इंदौर निवासना, समस्त कार्य में सफलता। रुचि बहन आज सर्विस ज्वाइन कर रहे हैं, उनके लिए बहुत बहुत मंगल भावना और शुभकामना प्रेषित करता हूँ। नीलम जी, पवन जी, दीपक जी, रश्मिका जी, कुमारी अबिका जी, अवरल जैन, गंगवाल परिवार, कानपुर निवासना, समस्त परिवार से श्रेष्ठ सिंह महावीर प्रसाद जी, ममता जी, मयंक जी, मेघा जी, प्रियंक जी, सिलाखा जी, नेहान जी, प्रियान जी, रिधान जी, सिद्धार्थ जी, सिद्धार्थ लोक लेक सिटी भोपाल निवासना, समस्त परिवार से श्रेष्ठ ऋषभ कुमार जी, आशा जी, अजीत जी, साधना जी, निशान जी, रूबी जी, पुण्यान जी, अंकित जी, पूजा जी, नमन जी, हर्षल जी, आस्था जी, दीपिका जी, अंचल जी, तेजा जी, बाराशुनी मध्य प्रदेश नमः समस्त परिवार से श्रेष्ठ विजय कुमार जी, निर्मला जी सेठी, समस्त परिवार, मीनाक्षी जी जैन, समस्त परिवार के लिए बहुत बहुत मंगल। हेमंत जी, श्रीमती श्रुति जी, रिद्धि जी, दिव्य जी, समस्त सेठी पर प्रवेश जैन के लिए बहुत बहुत मंगल शुभ। श्रीमती सुशीला जी जैन, समस्त परिवार, नोएडा निवासना, श्रीमान सुशील कुमार, सुमित्रा रानी, मुरली मनोहर जी, गोपाल कृष्ण, राजेश जी जैन, समस्त परिवार, दिल्ली निवासना, श्रेष्ठ अजय जैन, श्रीमती मंजू जी जैन, आशीष जैन, प्रियंका जैन, प्रियंका के लिए बहुत बहुत मंगल शुभकामना। श्रीमान बने इन भावना से समस्त मनवांछित कार्य भावना के साथ शुभकामनाएं देता प्रियंका और गुड़िया के लिए। साधना, अजित, सीमा, अंशी, अनर्घ, अनिकेत, समस्त परिवार से विजय लक्ष्मी जी, विजय जी, लक्ष्मीवती जी, संजय जी, संजना जी, अजय जी, सरिता जी, प्रभांशु जी, निधि जी, नीरज जी, भूमि जी, सागर निवासन, श्रीमती शांति जी, सिद्धसेन, सुधा जी, पदमचंद जी, राजकुमार जी, रोहित जी, नीलू जी, दिनेश जी, नेहा जी, अनुज जी, अर्पित जी, अर्का जी, शिवपुरी निवास समस्त परिवार से बबीता जी, राकेश जी, जिमी जी, मोदी परिवार, आदि जी मोदी, समस्त मुगावली वाले समस्त परिवार से पूर्णिमा जी, पुत्री प्रदीप जी जैन, दिल्ली निवासन, रिखबचंद जी, सचिन जी, निखिल जी, इंदिरा जी जैन, दिल्ली निवास समस्त परिवार, तनिमा जी, अमित जी, बीरेंद्र जैन, निर्मल जी जैन, नरेश जी गदिया, समस्त परिवार अजमेर निवास उपस्थित समस्त श्रावण समस्त दिगंबर जैन समाज भवन, समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना प्रेषित करता हूँ। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो ऋते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडे खंडे जय जय दय दय पच पच पाचे पाचे। ओम नमो रम झम झीं छीं हम शा झम वम रा या शा छाम छीं छूम छे छै चौम छोम छम छा छीं राम ह्रीं ह्रूं ह्रीं ह्रौ ह्रौं ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो ऋते भगवते श्रीमते। ठाडस्माकं परम पूज्य संत श्रवणाचार्य गुरुवर्ष विद्यासागर जी महामुनिन्द्रार्गतम समस्त भारत आचार्य मुनि आर्क संघ समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वायमस्माकं कार्यसिद्धार्थं सर्वगुणार्थं श्रीमद्भगवत हर सर्व परमेष्टि परम पवित्राय नमो नमः। समस्त शांति परवर्षि शांति भट्टारक पाद प्रसाद सद्धर्म श्री बलायु आरोग्य ऐश्वर्य विवृद्धिरस्तु सद्धर्म स्वस्य परस्वर्गा प्रसन्तुना। ओम वृषभद श्री। वर्धमान पर्यन्ता चतुर्विंशत्यरन्तु भगवन्तः सर्वज्ञः परमङ्गलां देव समस्तान्त्यारप्रतिवारिमत्र च सिद्धिं तन्वन्तु सद्धर्मकार्यमुत्र च सिद्धिं प्रच्छन्तु नः। ओम नमृते भगवते श्रीमते श्रीमत्मास्तिथंकरा श्रीमद्रत्नातुर्भाय दिव्य तेजमूर्ताय प्रभामंडल मंडिताय 10 गण शतान चतुर्श सहिताय समोसरण केवल ज्ञान लक्ष्य शोभिता अष्टादश षट् परमेष्टि परमपताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमयी व्याप्ताय अनंत संसार चक्रवर्ध अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक शंकराय सत्य ज्ञान भरत फला मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाती कर्म शंकराय अस्माकं श्रावक श्रेष्ठ श्रीमान श्रीमती शक्कर देवी जी, विनोद जी, सुमन जी, जैनेन्द्र जी, अर्चना जी, संजय जी, सुनीता जी, ज्योति जी, मिल्की जी, नैन्सी जी, निशी जी, आदर्श जी, रिदान जी, सिमनी निवास समस्त परिवार से श्रीमान सुनील कुमार जैन, श्रीमती साधना जैन, रुचि जैन को बहुत बहुत मंगल और शुभकामना प्रेषित करता हूँ। श्रीमान अमन जी जैन, निमांश जैन, समस्त परिवार इंदौर निवासी पवन जी, श्रीमती नीलम जी, दीपक जी, रश्मिका जी, अभि कुमार इबका जी, अविरल जी, गंवाल परिवार कानपुर निवासी समस्त तीर्थरक्षक समस्त गौरक्षक परिवार से व्याधिम धनंतु व्याधिम घनंतु व्याधिम घनंतु। श्री जन अभिषेक पूजन अस्माकं सेवका नाम सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नवरते भगवते प्रक्षिणा से दोष कर्मशाय दिव्य तेजमूर्ताय नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वगपति विनाशनाय सर्व चतुर्भद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम राम ह्रीं ह्रूं ह्रौं अशौसरमं सर्वविघ्न शांतिं कुरु कुरु मा सतुष्टिं कुरु कुरु मा सपुष्टिं कुरु कुरु स्वाहा। मम कामं गति कामं वलि कामं क्रोधं पापं वैरं च अग्निवायु भयं सर्वशत्रु विघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वचोरदुष्टभयं सर्वसर्वसिक संघातभयं सर्वग्रहभयं सर्वदोष व्याधि विडामरं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वशूल रोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कर्णरोगं फंगस रोगं समस्त रोगं च सर्वनरमारिं सर्वगजस्वगो महिष्मारिं सर्वासिद्धान विस्तुतो गुलपत्र पुष्प फलमारिं सर्वराष्ट्रमारिं सर्वक्रूर वैताल साकनी डाकनी भयानी सर्ववेदनीयं सर्वमोहिनीयं सर्वास्मारिं अस्माकं श्रावक श्रेष्ठ सुषमा सुभाष जी सरोज राणु अंजलि आरती आरव कुमार कमल सिद्धिवा सानवी आदित्य वर्धन पर सोनीपत निवासना श्रीमती शक्कर देवी जी जैन, विनोद जी जैन, सुमन जैन, जिनेन्द्र जैन, अर्चना जैन, संजय जैन, सुनीता जैन, ज्योति जैन, मिल्की जैन, नैन्सी जैन, निशी जैन, आदर जैन, रिदान जैन, श्रीनिवासना समस्त परिवार से श्रेष्ठ श्रीमान सुनील जैन, श्रीमती साधना जैन, अमन जैन, श्रीमती रुचि जैन, रुचि बहन के लिए बहुत बहुत मंगल शुभकामना, निवास जैन बेटे के लिए बहुत बहुत शुभकामना, हमेशा स्वस्थ रहें इन्हीं भावना के साथ। श्रेष्ठी पवन जी, श्रीमती नीलम जी, दीपक जी, रश्मिका जी, कुमारी अबिका जी, अबरल जी, गंगवाल परिवार कानपुर निवासना, बबीता जी, राकेश जी, जिमी जी, आशीष जी मोदी, आदिश जी मोदी परिवार मुंगावली निवासना इंदौर प्रवासना, पूर्णिमा जी जैन, पुत्री प्रदीप जैन, नई दिल्ली निवासना, रिखवचंद जी जैन, सचिन जैन, निखिल जैन, इंदिरा जी जैन, नई दिल्ली निवासना, तन्मय जैन, अमित जैन, बीरन जैन, हरियाणा हिसार निवासना, निमल जी, नरेश जी, गदिया अजमेर निवासना, समस्त परिवार से अजय जी, मंजू जैन, आशीष जी, प्रियंका जैन, प्रियंका गुड़िया के लिए बहुत बहुत शुभकामना, मंगल हमारे समस्त प्रकार के आदिवादी वर्ण समस्त प्रकार से लाभार्थम इन भावना के साथ बहुत सारी शुभकामना। अशुभ करजन दुखानि, अशुभ करजन दुखानि, अशुभ करजन दुखानि, दुष्टजन कृतान मंत्रतन दृष्टिमष्टि छल क्षेत्र दोषान सर्व दुष्ट देव दान अभि नरहासिंह दोषान सरष्टकली नाग्यन दोषान स्थावर जंगम वृश्चिक सर्पादि कृत दोषान श्री अष्टपद के दोषान परिषद माटन विद्वेषन मोहन वशीकरण दोषान ओम ह्रीं असभ्य श्री दिगंबर जैन ज्ञानोदिति छित नारी रस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्माण कर संपन्न संप्रदान चक्रम विक्रम सत्य तेजो बल सौरवीर शांति पूरे पूरे से जीवानंद सर्जनानंद सर्वभ्यानंद सर्वगोकुलानंद सर्वराजानंद सर्वग्राम नगर खेट करवट मट्टा पत्तन दोनक संभानंद्रम सर्वानंद्रम कुरु कुरु स्वाहा। तत्सुखम त्रिश्लोकेषु व्याधि वृषं वर्तम अभ्यं क्षयं रोग शस्त्रस्तु विदयते श्री शांतिरस्तु सिमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं समस्त शांतिहर्ता परिवारस्य तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलगोत्र धन्धानि सदा सन्तु सद्धर्म श्रीवलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं अमरस्य अवसनाद विद्याणवृन्तणं रोम सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमरस्य अवसनाद विद्याणवृन्तणं रोम सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमरस्य अवसनाद विद्याणवृन्तणं रोम सर्वशान्तिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासं सकल सुखफलितसल्पं धीरं वीरं सर्वच्छुत्कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रदत्त चै प्रतापं कान्तिं शांतिं समाधि वृत्तता जगमामुत्वां शांतिधारा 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 संपूजकानां प्रतिपालकनमिति इंद्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र। छत्र ले ले हाथों में शांक कांत मुच्चैस्ततं स्थिगत भानुकर प्रतापम मुक्ता फल प्रकर जाल बिभ्रद शोभम प्रख्यापयस्त्रिजगता परमेश्वरत्वम। ओम बृहस्पति छत्रत्रम स्थापयामि। कुंदावदात चल चामर चारु शोभम विभ्राजते तव बपु कल धौत कांतम उच्चैस्सांक शुचि निर्झर वारि धारे मुच्चैस्तटं सुरगिरेर्भिषात् कोमम्। ओम बृहस्पति छत्र चमृद्धं स्थापयामि। पानीय चंदन षदक्षत पुष्प पुंजै नैवेद्य दीपक शुदोप फल ब्रजेन। नारेली में भी ऑनलाइन शांत नारेली का तो नारेली नारेली के भगवान का भगवान ही वो तो एक चीज ऐसी है कि ऑनलाइन तो क्या, उसका तो मन से भी ध्यान करोगे तो भी तुम्हारा बेड़ा पार है। ज्ञानोदय तीर्थ में स्थित जो मुनिसुव्रतनाथ भगवान है, उनका तो शक्ति ऐसी है, विश्व की पहले सबसे बड़ी एनर्जी, सबसे बड़ी ताकत उसमें है। उसका तो स्वयं शांति धारा करता तो धन्य है, यदि वो ऑनलाइन भेज के करवाता है तो भी उतनी भागीदार है, और यदि मन से भी ध्यान करता है तो भी उस मूर्ति की इतनी शक्ति है कि मन से ध्यान करने के लिए वह मूर्ति उस भक्तांबर के श्लोक को सत करती है कि हे भगवान तत्संग कथापि जगताम दुरतानि अंतिम। आपका स्मरण तो ठीक रहा, आपका नाम और आपका कथा का स्मरण करते ही पापों का क्षय हो जाता है। ऐसी वो ज्ञानोदय स्थित मुनि सुब्रतनाथ भगवान की है। अभी उसका भी प्रश्न आया था कि वहां की मूर्ति में आज भी लोग ऑनलाइन कर रहे हैं। मिश्री बाबू ने विकास के पास समाचार भेजा कि ऐसी आज भी इस स्थिति में, ऐसे लॉकडाउन के अंदर एक दिन भी ऐसा नहीं गया जब वहां पर शांति धारा मुनि सुब्रतनाथ के लोग नहीं कर रहे हो। जब मैंने कहा क्यों नहीं करेंगे, वो मूर्ति ही ऐसी विपदाओं के लिए तो है। तभी तो मैंने उस मूर्ति को जब मिला था तो सारे भारत से कहा था एक अलौकिक शक्ति मिली है जो सारे भारत के लिए एक संजीवनी बूटी काम करे। श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।